अथ शुद्धोदकस्नानं महा उद्गन्धेरगरुद्भवेः सुरभिणा कस्तूरिका वारिणा स्फुर्यात् सौरभयक्षकर्दमजलेः काश्मीरनीलेरपि पुष्पां भोभिरशेषतीर्थसलिलेः कर्पूरवा सुभरेहि स्नानां ते परकल्पयामि कमले भक्त्या तदां ग्रीकुरूं वस्त्रम माला कब्युति दाडी मिय कुसमा प्रस्फुरति सर्वोत्तमं मात सम्परिदेहि दिव्य वसनं भक्त्या मया कल्पितं मुक्ताभिर्ग्रथितं च कुञ्चुकमिदं स्वीकृत्यपितप्रभं तप्तस्वर्णसमानवर्णममलमथुलं प्रावारमङ्गी कुरु आचमने मोपालदिक्पालकिरीतिरत्न मरीचीराजित पादीठे दवे समाधि ते श्रीचांडिके मन ग्रहण पादुका नवरत्नयुते मैं अर्ते कमनीय तपनीय पादुके सबिलास पदधँ कृपया देवी तयो निधिय तम्म केशपाशसक्रमणम बहु फिर गुरुदूपहे सागरम दोपयित्वा भगवती तव केशान् कंक तीर्मार्ज इतवा सुरभि वीर झुटयन् वेष्टयामि शूरिवा जनं सुरमन् शूरीराचनमिन्दमम्बचक्षुषस्ते पिन्यस्तपन् कलाकया मयाय तनुनं मलिनमपि त्वदक्षिसब्रह्मेन्द्राय मियाय अलङ्कारमञ्जीरान् पदयोर्निधाय रुचिरान् विन्यस्तकाञ्चिकटो मुक्ताहारं गुरुज्झयोरनुपमां नक्षत्रमालां गले केयोराणिपूजेषु रत्नवलय श्रेणिः करे शुक्रमः ताटङ्के भवकर्णयोरविनिद दधे शीर्षे चूड़ा मणिधे तवदेवी हेम कुसुम याधा भास्थले मुक्ता राजि विराज हेमतिल नासुटे मौक्ति मातर्मुक्तिलिकाचकुचयो का सर्वांगुलेश् कट्या काञ्चन किङ्किणिरविनिदधे रत्नावतं सुष्टुतं गन्धं प्रत्यङ्गं परिमार्जयामि सुचिना वस्त्रेण सां प्रोच्छनं कुर्वे केशकलापमायतरं धूपोतमेर्धूपितं काश्मी वेर विमल विमयजे सङ्घर्षसाम्पादितं भक्तत्राणपरे श्रीकृष्णगृहिणी श्रीचन्दनं गृह्यतां कुङ्कुं भालतले तवाति विमले काश्मीरकस्तूरिकां का कर्पूरा गर्भीकरोमिति लकम् देहे अगुङ्गराङ्ग तत भक्षो जादिषु रसं सिक्त्वा च पुष्पाव्रतिः पादौ कं कमलेपनादिविरह सम्पूजया विक्रमात् कचलं मां चाम्पेयकर्पूरकचन्दनादिके नानाविधिर्गन्धचये सुवासितं नेताञ्जनार्थाय हरिन्मणि प्रभां श्रीचण्डिके श्रीकुरुकज्जलं शुभम् अक्षतां रत्नाक्षते स्वां परिपूजयामि मुक्ताफलेर्वा रुचिरैरविन्देः अकाण्डिते देवी यवादिभिर्वा काश्मीरपङ्खाङ्किततण्डुलेर्वा अत्रं जननीचम्पकतिलमिदं पुरो मृगमधो अयमयमयपटवासक सुरविगन्धमिदं च चतुः समं सपदि सपदि सर्वमिदं परिगृह्यताम् सिन्दूरं मम सीमन्ते ते भगवति मया सादरं न्यस्तमेतत् सिन्दूरं ते कमले हर्षवर्षां तनोतु बालादित्युतिरिव सदा लोहिता यस्य वन्तं हरतु सततं चेतसा चिन्तयामि पुष्पाणि मंदार कुंद कर भी ललवांग पुष्पेश वांग सतत महाम परिपूजयामी जाती चपा बकुल चंपक केतकादि नाना विदानि कुसुमानि चति अर्पयामी पुष्पमालां पुष्पो गेदयोर तयंते तो हे सतत परि चलत कांति कंकोल जाले कुरुवाणा मज जदंतह करण विमलतां शोभितेवा त्रिवेणि मुक्ताभिहि पदमरागिर मरकतमणिबिर निर्मिता दिप्यमानेर नित्यम हारत्राइ तम भगवती कमले ग्रहीतां कंठमध्ये पुष्मालिकां समरप्यरामेहि